अग्रे पश्यामि तेजो निबिडतरकलायावनीलोपनीयम् पि योषात्मावितोकम् कदनु तदुतरे रम्यम् परमसुकरसा स्वातरो रावीतं रावीतं नारदाचिलसुपनिषस्तुरी मण्डले नीलाभं कुञ्चिदाग्रम् घनममलतरं संयतं चारुपज्ञा रिक्नोत्वं स्वभिराम वलयितमुदयचन्द्रकै पिञ्जचालै मन्तारशृन्निवीतं तव पृदुगभरीभारमालोकयेहम् ृगश्वेतो पुण्ड्रामपि च सुलित कालभालेन्दुवीति प्रत्यम् पूर्णानुकम्पा नवमृदुलहरी चञ्चलकृसे रालसिंहष्पावलिपरिलसितं नेत्रयुग्मं विभो न्द्रचायं विशालारुणकमलसलाकारमुक्ताधारं कारुण्यलोकलीलाशिशिरि तभुवनं क्षिप्यतामय्यनाथे हरिमणि मुगुरप्रोलसल्कण्डपाणिपाशामणि कुण्डलत्वन्त्री उन्मीलदन्दभग्निस्तुरुणयबिम्बाधरन्द प्रीतिप्रस्यन्द्यमन्दस्मित मधुरधरम् वक्रबुद्धा सदा मे बाहु द्वेन रक्वज्ज्वलवलयवृत शोणपाणिप्रवाळे नो पात्वं वेणुनाळिं प्रसदनयो मङ्गुली